सकलकार्यसिद्धिमन्त्र। ॐ नमो भगवते श्रीरामचन्द्राय। जयत्यति बलो रामो लक्ष्मणश्च महाबल राजा। जयति सुग्रीवो राघवेनाभिपालित। दासोऽहं कोसलेन्द्रस्य रामस्य क्लिष्टकर्मणः। हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजा। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। अर्दयित्वा पुरीं लङ्काम् अभिवाज्य च मैथिलीं। समृद्धार्दो गमिष्यामि मिषतां सर्वरक्षसां। धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि। पौरुषे च प्रतिद्वन्द्व शरैनं जहि रावणिं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। श्रीरामचन्द्रः श्रितपारिजातः समस्तकल्याणगुणाभिरामः। सीतामुखाम्बोरुहचञ्चरीकः निरन्तरं मङ्गलमातनोतु। मङ्गलं महत्।